पद्मासनस्तां विकसितवदनां पद्मवत्रायताख्यं यमाभां वेदवस्त्रां कारागलिदलहदेव पद्माम्बराङ्घीं सर्वालङ्कारयुक्तां सकलमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसर्वनुतां सर्वसम्पत्प्रदात्रीं सगुङ्गमविलेपनामणिगुश्चम्बकस्तूलिकां समान्धहजदेक्षणां सुदरतापवासाङ्कुशाम् अशेषजनभोगिणीमरणमाल्य भूषोज्ज्वलां जपाकुशोभासनां जपवेदोस्मरेदम्बिकां ओं हैं ह्रीं श्रीं श्रीमात्रे नमः अक्षिणे नमस्कार श्रीमात्रे नमः श्री महाकाली महालक्ष्मी समर्पयामि पूज्य श्रीलक्ष्मी दुर्गा देवता ध्यायामि आवाहयामि नवरत्नखचित सिंहासनं समर्पयामि पुष्पतुलीजलपादयोः भाग्यं समर्पयामि अस्तयोः अर्घ्यं समर्पयामि कुटेहाजलें समर्पयामि नमयामि ओम या ब्रह्मेर्यापराप्तायास्य पुष्पिणेः बृहस्पति प्रसोधास्तानमण्डलगुंहतः फलं मनोर्धर्म प्रवर्धम् यस्मात् तस्मात् सर्वं देस्यात् तदस्यान्नं प्रयुक्तवे फलदानकल्पोक्तिसम्पूर्णा सकलफलापाप्तिरस्तु ओं यन्यवर्धां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं हिन्देशं कामस्त्वं पुरुषानहम् अस्मपूर्वां प्रथमध्यां मस्तिनाथ प्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी सुकृतां कांसोऽस्मितां हिरण्यप्राकारां मात्रां ज्वलन्तीं धृतां दर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां ह्योपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रीं लोके देवदुष्टामुधारां तां पद्मनीं हें चरणमहं प्रपद्ये लक्ष्मीर्मेणस्यतां त्वां वृणे आदित्यवर्णे तपसो दिशातो वनस्पतिस्तव वृक्षोदभिल्वः तस्य फलानि तपसानि दन्तमायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमां देवसखकीर्तिश्च मननासः प्रादुर्भूतोऽस्मिराश्रेष्ठं कीर्तिमूर्तिं ददातु मे क्षुप्तिवासामलान् श्रेष्ठामलक्ष्मीर्नाशयाम्यहम् अभो नीलोञ्चनवे अभो तेमसमूर्धिञ्च चक्र नीलोञ्चन अभो तेमसमूर्धिञ्च सर्वार्निन्नतमे गृहातु गन्धद्वारां दराधृषां नित्यपुष्टां गहेषिणीम् ईश्वरेयं सर्वभूतानां तां ह्योपह्वये श्रियं मनसः काममाकूतं भाचः सत्यमसीमहि पशूनागं शोकमन्नश्च मह्यस्त्रे यथां यशः कर्दमेन प्रजाभूतामहि सम्भव कर्तमा श्रियं भासय मे कुले मातरं पद्ममालिनीम् आपस्त्रजन्तुनिग्धानि जक्ले तव समे गृहे निजदेवीं मातरं श्रियं भासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां ह्यमभालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां ह्यकरणीं धिष्ठिं पिङ्गलां पद्मभालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीमन्वगामिनीं यस्यां हिरण्यं प्रबोधं गावोधाश्चोस्मान् विद्वेषं पुरुषाहम् यस्य च प्रयतो भूत्वा गृह्यादाज्यवर्णहं श्रियः पञ्चदर्थं च श्रीकामस्य सञ्जपेतु श्रीमहाकाली महालक्ष्मी महासरस्वती देवता लक्ष्मी दुर्गा देवता ये नमः नारिकेल पञ्चामृतोदकस्नानं समर्पयामि मामूली जलं शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि వస్త్రాలు యజ్ఞాలు వేయండి జాకెట్ ముఖాలు తెచ్చుకుంటే అమ్మవారికి పెట్టుకోండి అతను పుష్పాలు పసుపు కుంకుమ వేయండి అభివస్త్రాः సువస్త్రాంజలిషాభిషేణోత్ప్యా పూజమానాः అభియంత్రాపర్వయమహజ్ఞాతిస్తానో దేవతవా శ్రీలక్ష్మీ దుర్గా దేవతాయే నమః वस्त्रयज्ञं समर्पयामि यज्ञोवेतं परं बहिर्गमयापधैर्यस्तादं परुस्तादौ आयुष्यमग्रिं मृतं च सत्रं यज्ञोवेतमनोत्थितेजः श्रीलक्ष्मी दुर्गा देवतायै नमः यज्ञोवेतं समर्पयामि उदयगन्नवेणि गन्धद्वारान्तराधृजां नित्यपुष्टां गृहीषणे ईश्वरेकं सर्वभूतानां तां ह्योपहेत्र्यं दिव्यश्री चन्दनं समर्पयामि आयनेतपराघ्नदुर्वारोन्दपुष्पिणेः हरदास्य पुण्डरीकान्ते आभराक्षांतोपयामि कुंकुमैः पूजयामि पशुవు కుంకుమాక్షతలు పుష్పాలు అన్నీ కూడా శ్రీమాత్రే నమః అంటూ ఈ నామాలు ఐదాక